शिवशक्त्यायुक्तो यति भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमभि अदस्त्वाम् आराध्याम् हरिहर विरिञ्चादिपिरवि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति धनियांसं पांसुं तव चरणपङ्केरुहभवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकान् विकलम् वहत्यैनं शौरिः कथमपि सहस्रेण शिरसां हरसंशुद्यैनं भजति भसीदो धूलन विधिम् अविद्यानाम् अन्तस्तिमिरमिहिरद्वीपनगरी जटानाम् चैतन्यस्तपकमकरन्दश्रुतिजरी धरिद्राणाम् चिन्तामणिगुणनिका जन्मजलदौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवदगणः त्वमेकार्णैवासी प्रकटितवरा भीत्यभिज्ञया भयात्रातुं धातुं फलममि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरो भीत्वां नत्वा रतिनयनलेह्येन वपुषाः मुनीनामभ्यन्तः प्रभवति हि मोहाय महता धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविसिकाः वसन्तः सामन्तो मलयमरुदायो धनरथः तथाप्येकः सर्वं हिमगिरिसुते कामभिकृपाम् अपाङ्गाते लब्ध्वा जगदितमनङ्गो विजयते क्वणत्काञ्जीदामा करिकलभकुम्भस्थननता परीक्षीणा मध्ये परिणतशरचन्द्र वदना धनुर्बाणान् पासं शृणिमभि तदानां करतलैः पुरस्तादास्तां नः पुरमदिदुराहो पुरुषिका सुदासिन्धोर्मते सुरविडपि वाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्ता मणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्क निलयाम् भजन्ति त्वां धन्याः कतिचन चिदानन्द लहरी महीमूलाधारे कमपि मणिपुरे हुतवहं सितं स्वाधिष्ठाने कृतिमरुतमाकाशमुपरि मनोभिभ्रूमत्ये स
सकलमभिमित्वा कुलपतं सहस्रारे पद्मे सह रहसि पद्या विहरसे सुधाधारा सारैः चरणयुगलान्तर्विकलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमत्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्टे गुहरिणी।